मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। प्राञ्च शब्दः दृष्टः, पुनः प्रत्यञ्च शब्दः, अग्रिमः अमुम् अञ्चति इत्यर्थे अदसि शब्दे उपपदे अञ्च धातोः क्विन् प्रत्ययः अमुम् अञ्चति इति विग्रहः अत्रैव वर्तते। मूले एव अमुम् अञ्चति इति विग्रहे एवञ्च अदस् शब्दः वर्तते, तस्मिन् उपपदे अञ्च धातोः क्विन् अदस् अञ्च अतः क्विन् प्रत्ययः, क्विन् प्रत्यये सर्वे वर्णाः लुप्यन्ते। अयं कित् प्रत्ययः इत्यतः अनिदितां हल उपधायाः ङिति कित् ङित् प्रत्यये परे उपधायां विद्यमानस्य नकारस्य लोपः भवति धातोः, अतः अञ्च इति धातुः वर्तते। उपधायां विद्यमानस्य नकारस्य लोपे अच् इत्यवशिष्टम्। अस्तु, ततः अग्रिमं सूत्रं विश्वग्देवयोश्च टेः अद्रि अञ्चतौ अप्रत्यये विश्वग्देवयोश्च टेरद्र्यञ्चताव अप्रत्यये अनयोः सर्वनाम्नश्च अनयोः विश्वक् देवयोः देव अनयोः सर्वनाम्नश्च टेः टिभागस्य स्थाने अद्र्यादेशः अद्रि इति अयम् आदेशः भवति अप्रत्ययान्ते अञ्चतौ परे। अप्रत्ययान्तो नाम कः इति चेत् अत्र प्रत्ययः अस्ति एव, क्विन् प्रत्ययः कृतः। एवञ्च अप्रत्ययान्तो नाम अश्रूयमाणः प्रत्ययः। क्विन् इत्यादि प्रत्ययाः कदापि न श्रूयन्ते, सर्वेपि वर्णाः लुप्यन्ते। तादृश प्रत्ययान्ते अञ्चतौ परे इत्यर्थः। अन्यः कश्चन ल्युट् प्रत्ययः कृतश्चेत् अन इत्यस्य श्रवणं भवति, अतः अप्रत्ययान्तत्वं न लभ्यते तदा। अप्रत्ययान्ते अञ्चतौ परे नाम अश्रूयमाणः यः प्रत्ययः अर्थात् यस्य प्रत्ययस्य सर्वे वर्णाः लुप्यन्ते तादृश प्रत्ययान्ते अञ्चतौ परे अद्रि इति अयम् आदेशः भवति। अत्र अदस्सिति सर्वनाम, तस्य टेः अद्रि इत्ययम् आदेशः। अतः अत्र टिसंज्ञा अस् इत्यस्य, अतः तस्य स्थाने अद्रि इति आदेशः। अद् अद्रि अच अस्तु। इदानीं यणि कृते अत्र अदद्रि अच् इत्यस्ति, यणि कृते अदद्रियच् अदद्रियच् इति जातम्। अदद्रियच् इत्यस्मात् सुप्रत्ययः प्रथमा विभक्ति एकवचने।
अस्तु। ततः अग्रिमं सूत्रम् अदसोसेर्दादुदोमः अदसः असेः दात् उ दः मः इति पदच्छेदः। कः अर्थः? अदसः असान्तस्य, सान्तः न, सकारान्तो न, असान्तस्य अदसः दात् परस्य, दकारात् परस्य उदूतौ, उत् ऊत्, उदूतौ स्तः दस्य मश्च, दकारस्य स्थाने मकारादेशः भवति। दकारात् परस्य वर्णस्य स्थाने उदूतौ, उत् ऊत् एतौ आदेशो भवतः। यदि दकारात् परः वर्णः ह्रस्वेन सदृशः तदा उत् इति आदेशः भवति। दकारात् परः वर्णः दीर्घेन सदृशः चेत् तदा ऊत् इति आदेशः भवति। अत्र सूत्रे उ इत्येव पदं वर्तते। अदसः असेः दात् उ। उ इत्यनेन ह्रस्वस्य दीर्घस्य च ग्रहणं, समाहारः। उ उ अनयोः समाहारः, उश्च ऊश्च अनयोः समाहारे उ इति रूपम्। अतः द्वयोः वर्णयोः अपि ग्रहणम्। उ इति ह्रस्व दीर्घयोः समाहारद्वन्द्वः। आन्तरतम्यात् ह्रस्वव्यञ्जनयोः ह्रस्वः दीर्घस्य दीर्घः। अतः दकारात् परः वर्णः ह्रस्वः चेत् अथवा दकारात् परः वर्णः व्यञ्जनं चेत् तदा उत् इति आदेशः भवति। व्यञ्जनस्य स्थाने अपि आदेशः भवति, अचुवर्णः एव भवेत् इति नास्ति। दकारात् परः वर्णः दीर्घः चेत् तदा ऊत्, ऊकारः आदिश्यते। इदानीं सम्प्रति अस्मिन् उदाहरणे अदद्रियच सु इति स्थिते अदसु एवञ्च तस्मात् प्राक् नुमागमः भवति। उगिदचां सर्वनामस्थाने अधातोः, तत् सूत्रं पूर्वमस्ति। अतः आदौ उगिदचां सर्वनामस्थाने परे अधातोः इत्यनेन आदौ नुमागमः। नुमागमे कृते अदद्रिय अदद्रिय च नुमागमः अदद्रियन च स। ततः अनेन सूत्रेण अदसोसेर्दादुदोमः इत्यनेन ततः प्राक् हल्न्याभ्यो, अत्र सर्वं त्रिपाद्यां वर्तते, अतः सूत्रसङ्ख्या द्रष्टव्या भवति। तेन क्रमेण एव सूत्रं प्रवर्तनीयं। हल्न्याभ्यो इति सूत्रं सपादसप्ताध्याय्याम् अस्ति। अदसोसेर्दादुदोमः इति अष्टमे अध्याये द्वितीयपादे वर्तते। अतः आदौ हल्न्याभ्यो इत्यनेन सुलोपः, ततः संयोगान्तस्य लोपः भवेत्। संयोगान्त संख्या का अस्ति पश्यामः। तदेव संयोगान्तस्य लोपः।
संयोगान्तस्य अष्टमाध्याये द्वितीयपादे एवम् इदं सूत्रं पूर्वमस्ति। त्रयोविंशतितमं सूत्रं द्वितीयपादे एव। अतः संयोगान्तस्य लोपः इत्यनेन आदौ चकारस्य लोपः भवति। अदद्रियन् इत्यवशिष्टम्। ततः क्विन् प्रत्ययस्य कुः इति सूत्रेण नकारस्य स्थाने अतः क्विन् प्रत्ययः कृतः, अतः क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वम् अर्थात् नकारस्य स्थाने ङकारः। अस्मिन् पार्श्वे लिखामि अ द दृ य अदद्रिय नकारस्य स्थाने ङकारः अदद्रियङ् इति जातम्। इदानीम् अदसोसेर्दाददो महा इति सूत्रं प्रवर्तते। अत्र दकारः प्रथमः दकारः अस्ति, दकार तकारः वर्तते। दकारस्य मह इत्युक्तम्। एवञ्च दकारस्य मह दकारात् परस्य उदूतौ इति अस्ति, अतः ह्रस्वः अकारः वर्तते, अतः ह्रस्वः उकारः कर्तव्यः। एवञ्च अद इत्यस्ति, अमु इति भवति। दकारस्य मकारः अकारस्य उकारः। तस्य अग्रे पुनः दकारः अस्ति, तस्य दकारस्यापि मकारः भवति। मकारस्य अग्रे विद्यमानः वर्णः रेफः, अददृ रेफः अस्ति। व्यञ्जनस्य स्थाने अपि आदेशः भवत्येव, उत् इत्यादेशः, अतः रेफस्य स्थाने अपि उकारादेशः। एवञ्च अमुमु। ततः परं यकारः वर्तते य, ततः ङ। एवञ्च अदद्रियङ् इत्यासीत्, अदसोसेर्दादुदो महा इत्यनेन दकारस्य मकारे ततः परस्य वर्णस्य उकारे च कृते आमुमूयङ् इति रूपम् प्रथमाविभक्ति एकवचने। अस्तु, प्रक्रिया ज्ञाता वा? तत्र अदस् अञ्च तस्मात् क्विन् प्रत्ययः। क्विन् प्रत्यये कृते आदौ नकारस्य लोपः अनदितां हलोपथायाः क्ङिति इत्यनेन। ततः टेः स्थाने अद्रि इति आदेशः। अदस् अद् अद्रि अच अदद्रियच् इति प्रातिपदिकं, तस्मात् सुप्रत्ययः। सुप्रत्ययस्य लोपः हलङ्याभ्यो इति सूत्रेण। ततः चकारस्य लोपः संयोगान्तस्य लोपः इत्यनेन। नुमागमः पूर्वं भवति। नुमागमस्य नकारस्य स्थाने क्विन् प्रत्ययस्य कुः इति सूत्रेण ङकारः। अदद्रियङ् इति जाते अदसोसेर्दादुदो महा इत्यनेन दस्य मत्वे ततः परस्य वर्णस्य च उत्वे अमुमूयङ् इति रूपम्। ततः अमुमूयङ् आमुमूयञ्चौ प्रक्रिया समाना। नुमागमः अत्रापि भवति, सर्वनामस्थाने परे नुमागमः, अतः अत्रापि नुमागमः वर्तते। अमुमूयञ्चौ आमुमूयञ्चः आमुमूयञ्चम् आमुमूयञ्चौ सर्वनामस्थानं समाप्तं। ततः तत्र आदौ अग्रे यदा भसंज्ञा वर्तते तदा आदौ यण् सन्धिः न कर्तव्यः। इदं पूर्वमपि उक्तमासीत्, पूर्वस्य धातोः अपि एवमेव प्रक्रिया कृता। प्रत्यञ्च् इत्यत्र अन्तिमवाक्यं तदेव आसीत्। अत्र यण् न यतः इति लोपस्य विषये अन्तरङ्गोऽपि यण् न प्रवर्तते अकृतव्यूहाः इति परिभाषया प्रतीचः इति रूपं साधितम्। एवमेव अत्रापि आदौ यण् न भवेत्। एवञ्च अदद्रि अच इत्यतः प्रक्रिया कर्तव्या। अदद्रि अच इत्यस्मात् शस् अर्थात् अस् इति प्रत्ययः। इदानीम् अकारस्य लोपः भवति। सूत्रं पूर्वं पठितमस्ति, अचः। लुप्तनकारस्य अञ्चतेः भस्य अकारस्य लोपः, भसंज्ञा वर्तते, अतः अकारस्य लोपे
अदद्रि च ततः अदद्रु इकारस्य यः इकारः वर्तते तस्य दीर्घः चौ इति सूत्रेण पूर्वस्य अकारस्य लोपे कृते पूर्वस्य वर्णस्य दीर्घः अतः अदद्रि अदद्रि इकारस्य दीर्घे अदद्री इति रूपम् अदद्री अस ततः अदसोसेर्दादुदोमः इति सूत्रेण पुनः दकारस्य मकारः मु इति भवति अकारस्य उकारः अमु द्रि इत्यत्र दकारस्य मकारः रेफस्य उकारः अमुमु इ अमुमुयि एकं निमेषं जातम् अकारस्य किं कृतं चकारः अस्ति चकारः मया त्यक्तः अस्ति अत्र अतः अमुमुयि चकारः वर्तते अमुमुयि अस् योज्यते चेत् अमुमुयीचः इति रूपम् अस्तु अदस् अञ्च इदं सर्वं समानम् अदद्रि अच इति स्थिते आदौ यण् न भवेत् अकारस्य लोपः आदौ अकारस्य लोपे कृते पूर्वस्य वर्णस्य दीर्घः अतः अदद्रि च अस् इदानीं दकारस्य मकारः अकारस्य उकारः पुनः दकारस्य मकारः रेफस्य उकारः ईकारः तथैव अवशिष्यते चकारः अस्ति अस् इति वर्तते प्रत्ययस्य अतः च अस् चः रुत्वं विसर्गः एवञ्च अमुमुयीचः इति रूपम् अस्तु एवञ्च भसंज्ञा यत्र वर्तते तत्र एवं प्रक्रिया भवति आदौ यण् न भवति अन्यानि सूत्राणि प्रवर्तन्ते अमुमुयीचः इत्यत्र पुनः यण् सन्धिः न भवति अमुमु उकारः वर्तते तस्मात् ईकारः अस्ति किन्तु यण् न भवति किमर्थम् अदसोसेर्दादुदोमः इति सूत्रम् अष्टमे अध्याये द्वितीयपादे अस्ति इको एणच इति सूत्रं षष्ठाध्याये वर्तते अतः असिद्धम् इदम् एवञ्च उत्वं कृतम् इति यण् सन्धिविधायकं सूत्रं न जानाति अतः यण् न भवति अमुमुयीचः अमुमुयीचा अमुमुयग्भ्याम् इदं पुनः पूर्ववत् अर्थात् अमुमुयच इति भवति क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वम् अमुमुयग्भ्याम् अमुमुयग्भिः अमुमुयीचे अमुमुयग्भ्याम् अमुमुयग्भ्यः अमुमुयीचः अमुमुयग्भ्याम् अमुमुयग्भ्यः अमुमुयीचः अमुमुयीचोः अमुमुयीचाम् अमुमुयीचि अमुमुयीचोः अमुमुयक्षु इति रूपाणि अस्तु अग्रे मुत्वस्य असिद्धत्वात् न यण्
तदेव उक्तम् उत्तम तु त्रिपाद्यामस्ति एण् सपा सप्ताध्यायं वर्तते असिद्धत्वात् अमुमुयि इत्यत्र एण् सन्धिः न भवति। इदानीम् अन्यः कश्चन विचारः वर्तते अत्र अन्त्यपाठे अन्त्यसदेशस्य अत्र कश्चन प्रश्नः अलोन्त्यस्य इति परिभाषा वर्तते आदेशः सर्वदापि अन्त्यस्य स्थाने भवति इति तस्याः परिभाषायाः अर्थः। यदि अन्त्यस्य भवितुं नार्हति तर्हि अन्त्यसदेशस्य अन्त्यसमीपवर्तिनः स्थाने आदेशः भवति इति कश्चन नियमः। अन्त्यबाधे अन्त्यसदेशस्य सदेशो नाम समीपवर्ती इत्यर्थः अन्त्यसमीपवर्तिनः कार्यं भवति। सम्प्रति अस्मिन् सूत्रे अदसोसेर्दादुदोमः इत्यत्र अदसः इति वर्तते। अदसः इति स्थानषष्ठी अदसः स्थाने इत्यर्थः। एवञ्च अलोन्त्यस्य इति परिभाषा अत्र उपतिष्ठते। अलोन्त्यस्य इति परिभाषा उपतिष्ठते चेत् तदा अदसः अन्त्यस्य स्थाने आदेशः भवति इत्यर्थः। किन्तु अदसः अन्त्यस्य स्थाने आदेशः कर्तुं न शक्यते। किमर्थं? तत्र अन्त्यः वर्णः दात् परः दकारात् परः नास्ति। उदाहरणार्थम् अत्रैव अदद्रि इति आदेशे कृते अन्तिमः वर्णः कः? इकारः। इकारः रेफस्य अग्रे वर्तते न तु दकारस्य। इदं सूत्रं कुत्र प्रवर्तते? दकारात् परः यः वर्णः तस्य स्थाने उकारादेशः अथवा ऊकारादेशः भवति, दकारस्य वकारश्च। किन्तु अदद्रि इत्यत्र अन्त्यस्य स्थाने अर्थात् इकारस्य स्थाने अदसोसेः इत्यनेन उकारादेशः कर्तुं न शक्यते। किमर्थम्? इकारः दकारात् परो न रेफात् परः वर्णः, अतः अन्त्यस्य बाधः जातः। अर्थात् अन्त्यस्य स्थाने आदेशः कर्तुं न शक्यते। तदा किं भवति? अन्त्यसदेशस्य अर्थात् अन्त्यसमीपवर्तिनः एव आदेशः भवति इति कश्चन पक्षः। इदानीम् अमुमुयङ् इति एकः पक्षः, अमुमुयङ् इति रूपं भवति इति कश्चन पक्षः। अन्येपि पक्षाः अत्र वर्तन्ते, भाष्ये चर्चिताः। तदाश्रित्य अत्र कौमुद्यां विचारः क्रियमाणः अस्ति। द्वितीयः पक्षः कः? अन्त्यस्य स्थाने आदेशः भवेत्, किन्तु अन्त्यस्य भवितुं नार्हति चेत् अन्त्यसदेशस्य अन्त्यसमीपवर्तिनः आदेशः भवति। अतः इति परिभाषामाश्रित्य परस्य एव मुत्वम् इति वदतां मते इति केचन वदन्ति। तेषां मते द्वयोः दकारयोः अपि मकारादेशः न भवति। तर्हि कस्य भवति? द्वितीयस्य दकारस्य रेफस्य च स्थाने आदेशः भवति। अतः तेषां मते अदमुयङ् इति रूपम्। अमुमुयङ् इति नास्ति, अदमुयङ्। प्रथमस्य दकारस्य मकारः न कृतः, तस्य उकारः अपि न कृतः, अन्यत् सर्वं समानम्। अतः अदमुयङ् इति रूपम्। अस्तु, अयं द्वितीयः पक्षः। एवञ्च अमुमुयङ् इति एकं रूपं, केषाञ्चित् मते अदमुयङ् इति रूपं। तृतीयोपि कश्चन पक्षः वर्तते। अह सेः सकारस्य स्थाने यस्य सः असिः तस्य असेः इति व्याख्यानात् इति किञ्चित् व्याख्यानं कृतं। कुत्र व्याख्यानमिदम्? अदसोसेर्दादुदोमः इत्यत्र अदसः असेः इति पदमस्ति। असेः इति पदस्य असान्तस्य इति अर्थः वृत्तो लिखितः। अस्य अन्यः कश्चन अर्थः वर्तते। अह सेः सकारस्य स्थाने यस्य सः असिः। सकारस्य स्थाने अकारः यस्य भवति सः असिः। सकारस्य स्थाने अकारः कदा भवितुम् अर्हति? त्यदादीनामः इति सूत्रमस्ति। त्यदादीनाम् अकारादेशः विधीयते। एवञ्च त्यदादीनामः इति सूत्रेण यत्र अकारादेशः भवति
तत्र एव अदसोसेर्दादुदोमः इति सूत्रं प्रवर्तते इति केषाञ्चित् मतम्। अतः अत्र अधशब्दस्य स्थाने अदसो त्यदादीनामः इति सूत्रं न प्रवर्तते। विभक्तौ परतः त्यदादीनामः, अत्र विभक्तिः परे नास्ति, धातुः वर्तते, अतः त्यदादीनामः इति सूत्रं न प्रवर्तते। एवञ्च त्यदादीनामः इति सूत्रं यत्र न प्रवर्तते तत्र अदसः असेः अदसोसेर्दादुदोमः इति सूत्रमपि न प्रवर्तते इति तृतीयः पक्षः। तदेव उच्यमानमस्ति अत्र अह सेः सकारस्य स्थाने यस्य सः असिः तस्य असेः इति अर्थः। अदसः असेः इत्यत्र इति व्याख्यानात् त्यदाद्यत्वविषये त्यदादीनामः इति अत्वविषये एव मुत्वं न अन्यत्र इति कश्चन पक्षः। तस्मिन् पक्षे अस्मिन् उदाहरणे मुत्वमेव न भवति। तदा अदद्रियङ् इति रूपम्। एवञ्च उभयत्रापि मुत्वं न कृतं, प्रथमस्यापि नास्ति द्वितीयस्यापि नास्ति, तदा अदद्रियङ् इति रूपम्। एवञ्च एते सर्वेपि पक्षाः भाष्ये चर्चिताः वर्तन्ते। संगृह्य श्लोकोऽपि कश्चन भाष्ये एव उक्तः। कः श्लोकः? अदसोद्रे पृथङ्मुत्वं केचिदिच्छन्ति लब्धवत् केचिदन्त्यसदेशस्य न इत्येके असेर्हि दृश्यते। उभयोः अपि मुत्वं भवति इति केचन वदन्ति। अदसः अद्रेः पृथङ्मुत्वं, पृथङ् नाम द्वयोः अपि, प्रथमस्य द्वितीयस्य। केचिदिच्छन्ति लब्धवत् इति उदाहरणमस्ति, तद् सद्यः कृपोरोलः इति सूत्रविषये अस्ति, तद् न वदामि। अदसोद्रेः पृथङ्मुत्वं केचिदिच्छन्ति लब्धवत् केचित् अन्त्यसदेशस्य अन्त्यवाथे अन्त्यसमीपवर्तिनः एव आदेशः भवति इति केचन वदन्ति। न इत्येके कस्यापि मुत्वं न भवति इति अन्ये केचन वदन्ति। त्यदादीनामः इति सूत्रं यत्र प्रवर्तते तत्रैव मुत्वम् इति तृतीयोऽपि पक्षः वर्तते। इदं सर्वं भाष्ये चर्चितमस्ति। भाष्येऽपि बहवः पक्षाः सन्ति चेत् कः आश्रयणीयः इति प्रश्नः कृतः। सर्वोऽपि पक्षः समीचीनः इत्यर्थः। अर्थात् रूपत्रयमपि साधु इत्येव। त्रयः पक्षाः उपस्थापिताः चेत् इदं त्रयमपि साधु इति भाष्यकारेण खण्डनं कृतम्। इदमेव रूपं समीचीनम् अन्यथा समीचीनम् इति उक्तं चेत् तदा कश्चन एकः एव पक्षः समीचीनो भवति। अत्र तु इदं त्रयमपि समीचीनम् इत्येव स्वीकृतमस्ति। अस्तु, एवञ्च अयं शब्दः समाप्तः। इदानीं पुनः दलकृत्यं पूर्वं यत् सूत्रमुक्तं विश्वग्देवयोश्च टेरद्रियञ्च तावप्रत्यये इति, तस्य दलकृत्यमिदं। विश्वग्देवयोः किम्? तत्र विश्वक्देवयोः अनयोः उदाहरणम् अत्र न दत्तम्। नाम प्रक्रिया समाना भवति। विश्वक् अञ्चति इति, विश्वक् नाम सर्वत्र, सर्वत्र गच्छति इत्यर्थः। विश्वक् अञ्चति इत्यर्थे विश्व किं भवति? विश्वक् इत्यस्ति। अत्र टेः अर्थात् अक् इत्यस्य स्थाने अद्रि इत्यादेशः। विश्वद्रि, तस्माद् अञ्च धातुः अच्, विश्वद्रियङ् इति रूपं भवति प्रथमाविभक्तौ एकवचने। विश्वद्रियङ्, विश्वक् अञ्चति इति विश्वद्रियङ्। एवं देवम् अञ्चति इति देवद्रियङ् इति रूपं। तत् रूपम् अत्र न दत्तं, प्रक्रियायां कोऽपि विशेषः नास्ति इति कारणेन केवलं दलकृत्यं चर्च्यते। इदानीं विश्वग्देवयोः किम्? विश्वग्देवयोः इति पदं किमर्थम् इति चेत् अन्यत् किमपि पदम् उपपदं चेत् तदा अद्रि इति आदेशः न भवति। उदाहरणार्थम् अश्वाचि, अश्वम् अञ्चति
इत्यर्थे अश्वशब्दे उपपदे अंच धातोः क्विनि तस्मात् स्त्री प्रत्ययोऽपि कृतः ई इत्यस्ति अत्र एवञ्च स्त्री प्रत्यये कृते अश्वाची इति रूपम् अत्र अश्वशब्दः उपपदे वर्तते विश्वक्शब्दोऽपि नास्ति देवशब्दोऽपि न वर्तते एवञ्च अद्रि इति आदेशः न भवति तस्मात् अश्वाची इति रूपम् अंचतौ किम् अंचतौ परे एव अद्रि इत्यादेशः इत्युक्तमस्ति किमर्थं विश्वयुक् अत्र युज धातुः अंच धातुः नास्ति तस्मात् विश्वक्शब्दः अस्ति चेदपि तस्य टेः स्थाने अद्रि इत्येवम् आदेशो न भवति अप्रत्यये किम् अप्रत्ययान्ते अंचतौ परे इत्युक्तम् अप्रत्ययान्ते इत्यस्य अर्थः उक्तः कः अर्थः प्रत्ययः यः प्रत्ययः न श्रूयते तादृश प्रत्ययान्ते अंचतौ परे यदि अप्रत्यये इति न उक्तं विश्वगञ्चनम् इत्यत्रापि अद्रि इति आदेशः स्यात् अत्र अंच धातोः ल्युट् प्रत्ययः श्रूयमाणः अस्ति अनम् अन इति रूपं ल्युट् प्रत्ययस्य एवञ्च यदि अप्रत्यये इति पदं नास्ति विश्वगञ्चनम् इत्यत्रापि अद्रि इत्ययम् आदेशः स्यात् अतः अप्रत्यये इति पदं सूत्रे अपेक्षितम् अस्तु इत्येवं दलकृत्यं दर्शितं पूर्वस्य अन्यः कश्चन विचारः तत्सूत्रसम्बद्धः एव अप्रत्ययग्रहणं ज्ञापयति अन्यत्र धातुग्रहणे तदादिविधिः इति तेन अयस्कारः अत्र इदं सूत्रं विश्वग्देवयोश्च टेरद्रियञ्चता वप्रत्यये इति सूत्रं षष्ठाध्याये तृतीयपादे वर्तते षष्ठाध्यायस्य तृतीयपादस्य आरम्भे उत्तरपदाधिकारः आरभ्यते अलुगुत्तरपदे इति सूत्रं षष्ठाध्यायस्य तृतीयपादस्य प्रथमं सूत्रम् एवञ्च उत्तरपदाधिकारः ततः आरभ्यते उत्तरपदे परे इत्यर्थः तस्य अनुवृत्तिः अस्ति अलुगुत्तरपदे ततः परं तत्र अलुक् प्रकरणं समासस्य समासम्बद्धविचाराः सन्ति तस्मिन् प्रकरणे एव इदमपि सूत्रं पठितमस्ति एवञ्च प्रश्नः कः इति चेत् उत्तरपदाधिकारे वर्तते अतः सूत्रस्य अर्थः कः भवति अंचुरूपे उत्तरपदे परे इत्यर्थः अतः अंचनम् इत्यस्ति चेत् अंचुरूपम् उत्तरपदं न अंचन इति उत्तरपदं जातम् अतः उत्तरपदाधिकारः वर्तते इति कारणेन अप्रत्यये इति पदं नास्ति चेदपि अंचुरूपे उत्तरपदे इत्येव अर्थः भवति अंचुरूपम् उत्तरपदं कदा भवितुमर्हति यदा सम्पूर्णः प्रत्ययः लुप्यते तदा एव अन्यथा एवम् अंचनम् इत्यादि रूपाणि भवन्ति तस्मात् उत्तरपदाधिकारे इदं सूत्रं वर्तते इति कारणेन एव इष्टः अर्थः सिद्ध्यति अतः अप्रत्ययग्रहणं व्यर्थम् इति प्रश्नः अस्तु इदं सूत्रम् उत्तरपदाधिकारे अस्ति उत्तरपदे परे इति अर्थः वक्तव्यः सूत्रे अंचु इति पदं वर्तते अतः अंचुरूपे उत्तरपदे परे अंचुरूपम् उत्तरपदं कदा भवितुमर्हति प्रत्ययः सम्पूर्णतया लुप्तश्चेदेव तस्मात् अप्रत्ययपदाभावेपि विश्वगञ्चनम् इत्यादौ अद्रि इति आदेशः न भवति अतः अप्रत्ययग्रहणं व्यर्थम् तदा उच्यते अप्रत्ययग्रहणं ज्ञापकम् इति अप्रत्ययग्रहणं ज्ञापयति किं ज्ञापयति अन्यत्र धातुग्रहणे तदादिविधिः अप्रत्ययः इति उक्तत्वात् अन्यत्र
इदं सूत्रं विहाय अन्यत्र यदि धातुः पठितः चेत् सूत्रे तदादेः ग्रहणं सः धातुः आदिः यस्य तादृशस्य शब्दरूपस्य ग्रहणम् अन्यथा किं भवति सर्वत्र उत्तरपदेति स्वीक्रियते चेत् तादृश धातौ परे केवलं धातुः यत्र दृश्यते तादृश स्थितौ एव सूत्राणि प्रवर्तेरन् तदा दोषः भवति कुत्र दोषः भवति अयस्कारः इत्यत्र दोषः भवति इदम् उदाहरणम् अस्माभिः पूर्वं पठितमस्ति सन्धिप्रकरणे अतः कृकमि कंस कुंभ पात कुशाकरणेष्वनव्ययस्य इति सूत्रं वर्तते तेन सूत्रेण कृधातौ परतः सकारादेशः विधीयते अत्र यदि उत्तरपदम् इति इदमपि तत्रैव अस्ति सूत्रम् एवञ्च उत्तरपदम् इति यदि स्वीक्रियते तर्हि अयस्कारः इत्यत्र सत्वं न स्यात् किमर्थं कार इत्यस्ति केवलम् अयस्कृत् इति वर्तते चेत् तत्र कृ इति केवलम् अस्ति तु इति तु कश्चन आगमः सः अयस्कृत् इत्यत्र सकारः स्यात् अयस्कारः इत्यत्र सकारादेशः न स्यात् अतः कः नियमः अपेक्षितः धातुग्रहणे इदं सूत्रं विहाय विश्वग्देवयोश्च टेरद्रञ्च तावप्रत्येत सूत्रं विहाय अन्यत्र धातुग्रहणे तदादेः ग्रहणम् इति नियमः अपेक्षितः सः नियमः अस्मिन् सूत्रे अप्रत्ययग्रहणेन लभ्यते अन्यथा अप्रत्ययग्रहणं व्यर्थमेव एवञ्च अप्रत्ययग्रहणं ज्ञापकं किं ज्ञापयति अन्यत्र धातुग्रहणे तदादि विधिः इति नियमं ज्ञापयति एवञ्च अयं नियमः वर्तते चेत् तदा धातुग्रहणे अतः कृकमि इत्यत्र कृ इति धातोः ग्रहणमस्ति अतः तदादि विधिः कृ धातुः आदिः यस्य तादृशस्य तादृशे शब्दे परे सकारादेशः भवति इत्यर्थः अतः अयस्कार कारशब्दे परे किमर्थं कृ धातुः आदिः कार इत्यत्र अतः तस्मिन् परे अपि सकारादेशः भवति इति इष्टं रूपं सिद्ध्यति तस्मात् अप्रत्ययग्रहणं ज्ञापनार्थम् अपेक्षितम् इति सः अस्तु अयस्कारः अतः कृकमि इति सः इति प्रयोजनम् अप्रत्ययग्रहणस्य अस्तु अग्रिमः शब्दः उदञ्च उदक् उत् अञ्चति इति विग्रहे उदुपसर्गपूरक अंच धातुः क्विन् उत्तरपदाधिकारे प्रत्ययग्रहणे न तदन्तग्रहणं सत्यं प्रत्ययग्रहणे तदन्तग्रहणं नास्ति धातुग्रहणे तदादिविधिः वर्तते अस्तु तदादिविधिः धातुः विषये सूत्रं कुत्र अस्ति अतः कृकमिकंस वस्तुतः इदं सूत्रं उत्तरपदाधिकारे नास्ति अतः कृकमिकंस इति अष्टमाध्याये तृतीयपादे वर्तते किन्तु समासः इति पदमस्ति अतः उत्तरपदम् आक्षिप्यते एवञ्च उत्तरपदे परे इति अर्थः लभ्यते साक्षात् अनुवृत्त्या न प्राप्तम् उत्तरपदे इति किन्तु समासः समासे इदं सूत्रम् इति वर्तते इत्यतः उत्तरपदम् इति आक्षेपेण प्राप्यते समासस्य उत्तरपदं भवेदेव अतः उत्तरपदमिति प्राप्तम् एवञ्च उत्तरपदे परे इति यदि अर्थः क्रियते तर्हि अयस्कारः इति रूपं न स्यात् इति क्लेशः अतः अन्यत्र धातुग्रहणे इदं सूत्रं विहाय अन्यत्र एवञ्च उत्तरपदाधिकारे भवेत् इति नास्ति अन्यत्र यत्र कुत्रापि अष्टाध्याय्यां धातुग्रहणे तदादिविधिः वर्तते इति अर्थः लभ्यते अस्तु अग्रिमम्
अग्रिमः शब्दः उत्पसर्गपूर्वक अंच धातोः क्विन् प्रत्ययः उत् अंच प्रक्रियापूर्वक कर्तव्या क्विन् प्रत्ययस्य नकारस्य लोपः भवति अतः उदच् इति प्रातिपदिकं तस्मात् सुप्रत्ययः सुप्रत्यये कृते पुनः नुमागमः अतः उदञ्च इति रूपं सिद्धं प्रत्ययस्य लोपः हनीयाभ्यो इत्यनेन क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वम् अतः उदङ् इति रूपं सिद्ध्यति उदङ् उदञ्चौ उदञ्चः उदञ्चं उदञ्चौ ततः किं भवति उद अच द्वितीया भक्ति बहुवचनम् अस् इति प्रत्ययः सूत्रं वर्तते उद ईत् उच्छब्दात् परस्य लुप्त नकारस्य अंचतेः भस्य अकारस्य ईत् स्यात् उच्छब्दात् परस्य अत्र उत् शब्दः वर्तते लुप्त नकारस्य लोपः कृतः अनुदितां हलोपधायाः इति इत्यनेन तादृश अंचतेः भस्य भसंज्ञा अस्ति अस्य इति प्रत्यये परे भसंज्ञा वर्तते अकारस्य स्थाने ईकारादेशः भवति ईच् इति रूपम् उद् ईच् अस् उदीचः उदीच उदच् भ्यां कुन् प्रत्ययस्य कुः उदग्भ्यां जस्तमपि भवति अतः उदग्भ्याम् उदीचा उदग्भ्याम् उदग्भिः उदीचे उदग्भ्याम् उदग्भ्यः उदीचः उदग्भ्याम् उदग्भ्यः उदीचः उदीचोः उदीचाम् उदीचि उदीचोः उदक्षु इति रूपम् तत्र चर्त्वं खरि च इति चर्त्वं प्रवर्तते अस्तु अग्रिमः शब्दः सम्यच् सम् इति उपसर्गः सम् उपसर्गपूर्वक अंच धातुः सम् अंचति इति विग्रहे अंच धातोः पुनः क्विन् प्रत्ययः प्रक्रिया समाना अत्र एकं सूत्रमस्ति पुनः समस्समि अप्रत्ययान्ते अंचतो परे समः समी इति आदेशः स्यात् सम् इत्यस्य स्थाने सम् अच् इति वर्तते समः समी इति आदेशः अतः समी अच् ततः परं सुप्रत्ययः नुमागमः पुनः समाना प्रक्रिया प्रत्ययस्य हनीयाभ्यो इति लोपः संयोगान्तस्य लोपः इत्यनेन चकारस्य लोपः क्विन् प्रत्ययस्य कुः इत्यनेन नकारस्य नकारः अत्र यणि कृते सम्यङ् इति रूपं सम्यङ् सम्यञ्चौ सम्यञ्चः सम्यञ्चं सम्यञ्चौ शस् प्रत्यये परे भसंज्ञा वर्तते समी इति आदेशः भवत्येव आदौ यण् सन्धिः न कर्तव्यः समी अच अस् अकारस्य लोपः भवति अचः इत्यनेन ततः दीर्घः अतः समीचः इति रूपम् अस्तु सम्यञ्चं सम्यञ्चौ समीचः समीचा सम्यग्भ्यां सम्यग्भिः समीचे सम्यग्भ्यां सम्यग्भ्यः समीचः सम्यग्भ्यां सम्यग्भ्यः समीचः समीचोः समीचां समीचि समीचोः सम्यक्षु अस्तु अग्रिमः शब्दः सः अंचति इत्यर्थे सः शब्दे उपपदे अंच धातुः क्विन् प्रत्यये कृते पुनः अच इत्यवशिष्यते अग्रिमं सूत्रं सहस्य सध्रिः
सह शब्दस्य स्थाने सध्री इति आदेशः भवति अप्रत्ययान्ते अञ्चतौ परे। अतः सध्री अच अग्रे प्रक्रिया पूर्ववदेव कर्तव्या। पुनः सुप्रत्ययः नुमागमः हल्याभ्यो लोपः संयोगान्तस्य लोपः कुन् प्रत्ययस्य कुः सध्रियं सध्रियं सध्रियञ्चौ सध्रियञ्चः सध्रियञ्चं सध्रियञ्चौ सध्रीचः अकारस्य लोपः चौ इत्यनेन पूर्वस्य वर्णस्य इकारस्य दीर्घः। अस्तु च प्रक्रिया समाना। अग्रिमः शब्दः तिरस् शब्दे उपपदे पुनः अञ्च धातोः क्विन् प्रत्ययः। तत्र सूत्रं वर्तते तिरसस्तिरि अलोपे तिरसस्तिर्यलोपे अलुप्त अकारे अञ्चतौ अप्रत्ययान्ते परे तिरसः तिरि आदेशः स्यात्। अलुप्त अकारे इत्यस्ति एवञ्च अकारस्य लोपः भवति चेत् तदा अयम् आदेशः न भवति। अकारस्य लोपः कुत्र भवति भसंज्ञायाम्। अतः भसंज्ञा यत्र अस्ति तत्र अयम् आदेशः नास्ति। अलुप्त अकारे अञ्चतौ अप्रत्ययान्ते परे तिरसः तिरि इति आदेशः। एवञ्च तिरस् शब्दः तिरि इति आदेशे कृते तिरि अंच इत्यस्मात् क्विन् अच् इत्यवशिष्यते। तिरियच् पुनः प्रक्रिया समाना तिरियङ् इति रूपं। तिरियङ् तिरियञ्चौ तिरियञ्चः तिरियञ्चं तिरियञ्चौ एतावत्पर्यन्तं समानं रूपम्। अग्रे भसंज्ञा अस्ति अतः तिरि इति आदेशः न भवति। एवञ्च तिरस् तिरस् अच् अस् इति प्रत्ययः। अत्र अचः इति सूत्रेण अकारस्य लोपः भवति। तिरस् च तिरश्च अस् तिरश्चः इति रूपम्। स्तोस्तु नास्तु इति स्तुत्वम्। अतः तिरश् शकारः तिरश्चः। अस्तु एवञ्च तिरियं तिरियञ्चौ तिरियञ्चः तिरियञ्चं तिरियञ्चौ तिरश्चः तिरश्च तिर्यग्भ्याम्। अत्र तिरि इति आदेशः भवति। किमर्थं भ्यां प्रत्यये परे पदसंज्ञा वर्तते भसंज्ञा नास्ति। अतः आदेशः वर्तते तिर्यग्भ्यां तिर्यग्भिः तिरश्चे तिर्यग्भ्यां तिर्यग्भ्यः तिरश्चः तिर्यग्भ्यां तिर्यग्भ्यः तिरश्चः तिरश्चोः तिरश्च तिरश्चि तिरश्चोः तिर्यक्षु। अस्तु एवञ्च एतावता सर्वेपि शब्दाः दर्शिताः। इदानीम् अञ्च धातोः अर्थद्वयमस्ति अञ्चु गति पूजनयोः इति। एतावत्पर्यन्तं यानि रूपाणि दर्शितानि तानि गत्यर्थक गत्यर्थमाश्रित्य पूजार्थे कश्चन विशेषः वर्तते। तदस्ति अग्रिमेण सूत्रेण उच्यते न अञ्चेः पूजायाम्। पूजार्थस्य अञ्चतेः उपधायाः नस्य लोपः न स्यात्। क्विन् प्रत्यये परे अनिदितां हल उपधायाः क्निति इति सूत्रेण नकारस्य लोपः भवति इति पूर्वमुक्तं। सर्वत्रापि लोपः एतावता कृतः आसीत्, किन्तु सः लोपः गत्यर्थे एव भवितुमर्हति। पूजार्थकः चेत् अञ्च धातुः नकारस्य लोपः न भवति। अस्तु एवञ्च अनिदितां हलोपधायाः इत्यस्य अपवादसूत्रमिदं नाञ्चेः पूजायाम् इति। अतः पुनः तत्र अलुप्तनकारत्वात् न नुम् प्राङ् नकारस्य लोपः एव न भवति इदानीम्। अतः प्र अञ्च
इत्येव। पूर्वं प्र अच इति प्रातिपदिकं स्वीकृतमासीत्, इदानीं तु प्र अञ्च इति प्रातिपदिकं। प्र अञ्च इत्यस्मात् सुप्रत्ययः हनीयाभ्यो इति सुप्रत्ययस्य लोपः, संयोगान्तस्य लोपः इत्यनेन चकारस्यापि लोपः। प्र अन क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वम्। प्राङ् इति रूपं, प्राङ् प्राञ्चौ प्राञ्चः। तत्र अचः इति यत् सूत्रमासीत् पूर्वं यद् दृष्टं, लुप्तनकारस्य अञ्चतेः फस्य अकारस्य लोपः इत्युक्तम्। एवञ्च नकारस्य लोपः भवति चेदेव अचः इति सूत्रं प्रवर्तते। अचः इति सूत्रं यत्र प्रवर्तते तत्र एव चौ इति सूत्रं प्रवर्तते। एवञ्च पूजायाम् नकारस्य लोपः एव न भवति इत्यतः अचः चौ द्वयोः सूत्रयोः अपि प्रवृत्तिर्नास्ति। तस्मात् प्राङ् प्राञ्चौ प्राञ्चः, प्राञ्चं प्राञ्चौ प्राञ्चः इत्येव, प्राचः इति पूर्वं रूपं दर्शितं, तथा अत्र न भवति पूजायां। प्राञ्चः प्राञ्चा प्राङ्भ्यां, प्राञ्च चकारस्य लोपे कुत्वे प्राङ्भ्यां, प्राङ्भ्यां प्राङ्भिः इत्यादि। प्राङ् प्राञ्च सु इत्यत्र सप्तमी बहुवचने। पदसंज्ञास्ति, अतः संयोगान्तस्य लोपः इत्यनेन चकारस्य लोपः। प्रान् क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वे प्राङ्। प्राङ् सु इत्यत्र ङकारः अस्ति, अतः ङणोः कुक्टुक्षरि इति सूत्रं सन्धिप्रकरणे पठितमस्ति। एवञ्च ङकारः वर्तते, अग्रे सकारः शर्वर्णः, तस्मात् ङणोः कुक्टुक्षरि इति सूत्रेण कुक् आगमः। प्राङ् क सु चयो द्वितीया शरि पौष्करसादेरिति वाच्यमिति वार्तिकमपि तत्र पठितमासीत्। पौष्करसादेः मते द्वितीयः वर्णः भवति, तेषां मते द्वितीयः वर्णः, एवञ्च अन्येषां मते न भवति। अतः द्वितीयः वर्णश्चेत् प्राङ्ख् सु इति एकं रूपं, प्राङ्ख् सु इति एकं रूपं। यदि द्वितीयः वर्णः न भवति तदा एकनिमिषं, प्राङ् षत्वं करणीयम्। इन्कुभ्यां कवर्गः अस्ति। प्राङ्ख्षु इति एकं रूपं। खकारः न भवति चेत्, द्वितीयः वर्णः न भवति चेत् तदा प्राङ् खकारः अस्ति, सकारस्य षत्वे प्राङ्क्षु इति द्वितीयं रूपं। ङोः कुक्टुक्षरि इति सूत्रमेव विकल्पेन प्रवर्तते, अतः कुगागमे अकृते प्राङ् ङकारः अस्ति, सकारस्य षत्वे प्राङ्क्षु इति तृतीयं रूपं। रूपत्रयम् अत्र दर्शितमस्ति। प्राङ्क्षु, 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 प्राङ्क्षु इति त्रीणि रूपाणि भवन्ति। अस्तु, तत्र नुमागमः किमर्थं न भवति? यत् अलुप्तनकारत्वात् न नुम् इति लिखितं। सूत्रं किमस्ति? उगिदचाम् अचाम् इति पठितमस्ति सूत्रे, अञ्चाम् इति नास्ति। अर्थात् यदा नकारस्य लोपः भवति तदा एव नुमागमः। एवञ्च अत्र पूजायां नकारस्य लोपः नास्ति, अतः नुमागमोऽपि नास्ति। सः एकः विषयः। एवं पूजार्थे प्रत्यङ्गादयः, एवमेव पूजार्थे पूर्वोक्ताः शब्दाः पूजार्थे निष्पादनीयाः। अर्थात् पूजार्थे नकारस्य लोपः न भवति, नकारस्य लोपः नास्ति चेत् नुमागमः नास्ति। पुनश्च अचः इति अकारस्य लोपः नास्ति, चौ इति पूर्वस्य दीर्घः नास्ति। एवञ्च सर्वत्रापि नकारः श्रूयते धातुः विद्यमानः इति भेदः। अस्तु, प्रश्नः अस्ति वा? एवञ्च अञ्च धातोः
अन्तुधातुसम्बद्धा प्रक्रिया समाप्ता। इदानीम् अन्यः धातुः कृञ्च कौटिल्य अल्पीभावयोः इति कश्चन धातुः वर्तते। तस्मात् धातोः पुनः क्विन् प्रत्ययः ऋत्विग्दधृक्स्राग्दिगुष्णिगञ्चु युजि कृञ्चाञ्च कृञ्च इति पठितमस्ति। इत्यनेन सूत्रेण नलोप अभावः क्विन् प्रत्ययः चेदपि नकारस्य लोपः न भवति। नलोप अभावः अपि तेन सूत्रेण एव निपात्यते। अतः कृञ्च क्विन् प्रत्यये कृते सर्वेपि वर्णाः लोप्यन्ते। तस्मात् कृञ्च इत्येव प्रातिपदिकं। तस्मात् सु प्रत्ययः हल्ङ्याभ्यो इति प्रत्ययस्य लोपः, संयोगान्तस्य लोपः इत्यनेन चकारस्य लोपः, कृन् इत्यवशिष्टं। क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वे नकारस्य स्थाने ङकारः, अतः कृङ् इति रूपम्। कृङ् कृञ्चौ कृञ्चः, कृञ्चं कृञ्चौ कृञ्चः इत्यादीनि रूपाणि। कृङ्भ्यां चकार संयोगान्तस्य लोपः इत्यनेन चकारस्य लोपः, कुत्वं कृङ्भ्याम् इति रूपम्। अस्तु। अग्रिमः शब्दः पयोमुच्, पयः मुञ्चति इति पयोमुच्। मेघः पयोमुच् शब्दात् पयोमुच् अत्र क्विन् प्रत्ययः न भवति। तर्हि सूत्रे ऋत्विक् दधृक् इत्यत्र अयं शब्दः न पठितः। तस्मात् क्विन् प्रत्ययश्चेत् चोः कुः इत्यनेन कुत्वं, किञ्च कुत्वे कृते चकारस्य स्थाने ककारः, पयोमुक् झलां जशोन्ते पयोमुग् वावसाने पयोमुक् पयोमुग्, पयोमुक् पयोमुक् पयोमुचौ पयोमुचः पयोमुचं पयोमुचौ पयोमुचः पयोमुचा पयोमुग्भ्यां पदसंज्ञा अस्ति। अतः झलि पदान्ते च पदान्तेपि कुत्वं भवति। पयोमुग्भ्यां पयोमुग्भिः इत्यादीनि रूपाणि। ततः अग्रिमः शब्दः व्रश्च धातोः सु उपसर्गपूर्वक व्रश्च धातोः क्विन् प्रत्ययः। सु इति उपसर्गः, व्रस्तु छेदने इति धातुः। तस्मात् क्विन् प्रत्ययः। क्विन् प्रत्यये सर्वे वर्णाः लोप्यन्ते, किन्तु क्विन् प्रत्यये परे सम्प्रसारणं भवति। व्रश्च धातोः सम्प्रसारणं पूर्वमपि आगतमस्ति। यणः स्थाने इक् इकः प्रयोगः सम्प्रसारणम् इति कथ्यते। अत्र यद्यपि यण्वर्णद्वयमस्ति धातौ वकारः रेफश्च, द्वितीयस्य एव सम्प्रसारणं भवति। अतः सु व रेफस्य स्थाने ऋकारः, यणः स्थाने इक्। अतः सु व ऋ अकारः वर्तते, व्र अन्ते अकारः अस्ति, ततः श्च। सम्प्रसारणाच्च सम्प्रसारणात् अचि परे अकारः वर्तते पूर्वरूपम्। एवञ्च ऋकारः अकारः उभयोः स्थाने ऋकारः एव आदिश्यते। अतः सुवृश्च इति प्रातिपदिकम्। सुवृश्च। अस्तु। इदानीं सुवृश्च सु सुवृश्च इति प्रत्ययः। ततः संयोगान्तस्य
लोपः भवति। प्रथमं हल्ङ्याभ्यो इत्यनेन सकारस्य लोपः। व्रश्च इदानीं व्रश्च भ्रश्च सृज मृज यज राज भ्राज छशां शः इति सूत्रेण चकारस्य स्थाने षकारादेशः भवेत्। पूर्वमस्ति, एकं निमिषं सूत्रसङ्ख्यां पश्यामः। व्रश्च भ्रश्च संख्या अष्टमाध्याये द्वितीयपादे 36तमं सूत्रं व्रश्च भ्रश्च स्को संयोगाद्योः कुत्र अस्ति? स्को संयोगाद्योरन्ते च इति सूत्रम्। अष्टमा स्को संयोगाद्योरन्ते च इति पूर्वं वर्तते। अत्र वस्तुतः अयं वृश्च इति धातुः। वृश्च इति षकारः धातुः नास्ति, वृश्च इति अस्ति धातौ, सकारः वर्तते। ततः परं स्तुत्वेन षकारः कृतः अस्ति, अतः वृश्च इति रूपं सिद्धम्। एवञ्च प्रक्रियाकाले सकारः अस्ति इति विचिन्त्य एव प्रक्रिया कर्तव्या। यतः स्तोश्चुनास्थु सूत्रं तु अष्टमाध्याये चतुर्थे पादे अस्ति, अन्ते अस्ति, अतः तत् असिद्धं भवति इति पूर्वं किमपि सूत्रं वर्तते चेत्। अतः आदौ इदानीं स्को संयोगाद्योरन्ते च इति सूत्रं पूर्वं वर्तते चेत् आदौ स्को संयोगाद्योः इत्यनेन सकारस्य लोपः, यद्यपि षकारः दृश्यते किन्तु अयः सः सकारः, अतः सकारस्य लोपः भवेत्। अत्र तु क्रमः परिवर्तितः अस्ति। मूले व्रश्च इति षत्वं स्कोः इति सलोपः इति दत्तं, किन्तु आदौ स्कोः भवेत्। सु वृ च इदानीं व्रश्च भ्रश्च इत्यनेन षत्वे सु वृ षु, ततः परं छलां जशोन्ते इत्यनेन षकारस्य डकारः सु वृ ड, वावसाने सुवृट् सुवृड् इति रूपम्। सुवृट् सुवृट् सुवृश्चौ सुवृश्चः, सुवृश्चं सुवृश्चौ सुवृश्चः, सुवृश्चा सुवृड्भ्यां, तत्रापि स्को संयोगाद्योः इत्यादीनि सूत्राणि प्रवर्तन्ते, पदसंज्ञा अस्ति। सप्तमी बहुवचने सुवृड् सु इति स्थिते डस्सी धुट्, डात् परस्य सस्य धुडागमः, अतः धुडागमे कृते सु वृड सु धुडागमः सुवृड्थसु, ततः खरिच इति सूत्रं, धकारस्य खरिच इत्यनेन तकारः, डकारस्य खरिच इत्यनेन टकारः, सुवृट्सु इत्येकं रूपं। डस्सी धुट् इति सूत्रेण धुडागमः विकल्पेन भवति, धुडागमे अकृते सुवृट्सु इति द्वितीयं रूपं, रूपद्वयं भवति अत्र। अस्तु, इति चान्ताः चकारान्ताः शब्दाः समाप्ताः। इतः परं तकारान्त शब्दाः, ततः
प्रथमः तत्र महत् शब्दः वर्तमाने पृषन् महत् पृषत् तत्र पाठभेदः वर्तन्ते पृषत् बृहन् महत् जगच्छत्रुवच्च इति उणादिसूत्रं तेन सूत्रेण महत् शब्दः निपात्यते शत्रुवत् इत्युक्तम् अतः शत्रुप्रत्ययस्य प्रत्यये सति यानि कार्याणि प्रवर्तन्ते शत्रुप्रत्ययान्तस्य यानि सूत्राणि प्रवर्तन्ते तानि सूत्राणि महच्छब्दविषयेपि प्रवर्तन्ते अतः शतप्रत्ययश्चेत् ऋकारः इत् तस्मात् उगित्वात् उगिदतां सर्वनामस्थाने इत्यनेन नुमागमः अस्ति शत्रुवत् भवति अयं शब्दः इत्यतः अस्यापि नुमागमः वर्तते महत् स नुमागमे कृते महन्त स ततः शान्तमहतः संयोगस्य इत्यनेन दीर्घः महान्त स हनुयाभ्यो इत्यनेन सकारस्य लोपः संयोगान्तस्य लोपः इत्यनेन तकारस्य लोपः महान् इति रूपम् अस्तु महान् महान्तौ महान्तः संबुद्धौ दीर्घः न भवति हे महन् हे महान्तौ हे महान्तः महान्तं महान्तौ महतः सर्वनामस्थान प्रत्ययपरेव नुमागमः अतः अग्रे नुमागमः नास्ति दीर्घोऽपि नास्ति महतः महद्भ्यां महतः महता महद्भ्यां महद्भिः महते महद्भ्यां महद्भ्यः महतः महद्भ्यां महद्भ्यः महतः महतोः महतां महति महतोः महत्सु अग्रिमः धीमच्छब्दः धीः अस्य अस्ति इति धीमान् धीमत् इति प्रातिपदिकं मतु प्रत्ययः वञ्च धीमत् सु इति स्थिते अग्रिमं सूत्रम् अत्वसन्तस्य च धातोः अतु अन्तस्य उपधायाः दीर्घः स्यात् धातुभिन्न असन्तस्य च असम्बुद्धौ सोपरे अत्वन्तस्य मतु प्रत्ययः एवं च अतु अन्ते वर्तते अतः अत्वन्तः अयम् अत्वन्तस्य उपधायाः दीर्घः उपधायां विद्यमानस्य अकारस्य दीर्घः भवति असम्बुद्धौ सौपरे इदानीं प्रश्नः आदौ दीर्घः कर्तव्यः उत उगिरतां सर्वनामस्थाने इत्यनेन नुमागमः कर्तव्यः इति अत्वसन्तस्य च धातोः इति षष्ठाध्याये चतुर्थपादे वर्तते तदपेक्षया नुमागमविधायकं सूत्रं परमस्ति पुनश्च यदि नुमागमः क्रियते तर्हि किम् आदौ यदि नुमागमः क्रियते तर्हि किं भवति धीमन्त् इति भवेत् एवञ्च नुमागमे कृते उपधायां कः वर्णः अस्ति नकारः अस्ति नकारस्य दीर्घः भवितुं नार्हति इदं सूत्रं किं वदति अत्वन्तस्य उपधायाः दीर्घः इति वदति नुमागमे कृते नकारः उपधायां वर्तते ततः नकारस्य दीर्घः भवितुं नार्हति एवञ्च इदं सूत्रम् अर्थात् सूत्रे दीर्घविधानमेव व्यर्थं स्यात् अतः परं चेदपि नुमागमविधायकं सूत्रं पुनः नित्यं कृते अकृते च प्रवर्तते दीर्घे कृते दीर्घे अकृते च नुमागमः कर्तुं शक्यते एव अतः नित्यं च परं नित्यं चेदपि नुमं बाधित्वा नुमागमं बाधित्वा वचनसामर्थ्यात् सूत्रे दीर्घविधानसामर्थ्यात् आदौ दीर्घः एव कर्तव्यः ततः नुमागमः भवति एवञ्च आदौ दीर्घे धीमात् इति रूपं ततः नुमागमः धीमान्त
हलिङ्याभ्यो इति प्रत्ययस्य लोपः संयोगान्तस्य लोपः तकारस्य लोपः धीमान् धीमान् धीमन्तौ असम्बुद्धौ सौपरे एव दीर्घः अन्यथा दीर्घो नास्ति धीमान् धीमन्तौ धीमन्तः धीमन्तं धीमन्तौ धीमतः धीमता धीमद्भ्यां धीमद्भिः इत्यादि धातोः अपि अत्वन्तस्य दीर्घः अत्र अग्रे ज्ञायते उदाहरणं पश्यामः गोमन्तम् इच्छति गोमान् गौः अस्य अस्ति इति गोमान् गोमन्तम् इच्छति इत्यर्थे क्यच् प्रत्ययः सुप आत्मनः क्यच् दशरथः पुत्रम् आत्मनः इच्छति पुत्रीयति दशरथः एवं गोमन्तम् आत्मनः इच्छति इत्यर्थे गोमच्छब्दात् क्यच् प्रत्यये कृते गोमत्य इति धातु सनाद्यन्ताः धातवः भवन्ति क्यच् प्रत्ययः सनादिषु वर्तते अतः तदन्तः धातुः तस्मात् गोमत्य इति धातुः गोमत्य इति धातोः क्विप् प्रत्ययः क्विप् प्रत्यये सर्वे वर्णाः लुप्यन्ते एव किन्तु गोमत्य इत्यत्र अकारस्य लोपः भवति अल्लोपोनः इत्यनेन यकारस्यापि लोपः भवति हलः अग्रे विद्यमानस्य यकारस्य लोपः यस्य हलः इति सूत्रेण अतः गोमत् इति प्रातिपदिकम् अवशिष्यते कः अर्थः गोमत् इत्यस्य यः गोमन्तम् इच्छति सः गोमत् इति प्रातिपदिकम् इति एका प्रक्रिया अथवा गोमानिव आचरति द्वितीयः अर्थः गोमानिव आचरति इत्यर्थे पुनः गोमच्छब्दात् आचारार्थे क्विप् क्विप् प्रत्ययश्च सर्वे वर्णाः लुप्यन्ते एवञ्च गोमत् इत्येव प्रातिपदिकम् अवशिष्यते द्वितीये अर्थे तदेव उक्तं गोमन्तम् इच्छति गोमानिव आचरति वा क्यजन्तात् प्रथमे गोमन्तम् इच्छति इत्यर्थे क्यच गोमानिव आचरति इति आचार क्विबन्ताद्वा कर्तरि कर्तृर्थे क्विप् प्रत्ययः एवञ्च गोमत् इत्यस्मात् यदि क्यच् क्रियते तर्हि गोमत्य इति धातुः तस्मात् क्विप् प्रत्यये कृते गोमत् इति प्रातिपदिकम् आचारार्थे यदि क्विप् क्रियते तर्हि गोमत् इति धातुः भवति धातोः पुनः कृत् प्रत्ययः कर्तव्यः पुनः क्विप् क्विप् द्विवारं भवति आचारार्थे एकः क्विप् कर्तृर्थे द्वितीयः क्विप् सर्वे वर्णाः लुप्यन्ते प्रथमवारं यदा क्विप् क्रियते गोमत् इति धातुः भवति द्वितीयः यदा क्विप् क्रियते गोमत् इति प्रातिपदिकं भवति अतः गोमत् इति प्रातिपदिकं सिद्धं तस्मात् अपि नुमागमः दीर्घः भवत्येव अत्वन्तस्य पथायाः दीर्घः इत्यत्र अतु इत्यनेन एतादृशः अपि शब्दः गृह्यते धातोः अत्वन्तस्य दीर्घः उगिदचाम् इति सूत्रे अच्ग्रहणं नियमार्थं धातोश्चेत् उगित् कार्यं तर्हि अञ्चतेरेव अत्र अयं धातुः खलु अधातोः धातुभिन्नस्य इति वर्तते अत्वसन्तस्य च अधातोः इत्यस्ति धातोः इदं कार्यं न भवेत् इति खलु अस्ति इति चेत् अत्र कश्चन विशेषः वर्तते इदानीम् उगिदतां सर्वनामस्थाने अधातोः इति सूत्रं वर्तते तत्र अधातोः इति पदं मास्तु तदा किं भवति सूत्रशरीरम् उगितः सर्वनामस्थाने इति कः दोषः अत्र इति चेत् कोऽपि इदानीम् अधातोः इति पदस्य अभावेपि कोऽपि दोषः न भवति उगितः सर्वनामस्थाने एकं निमेषम् अस्ति अत्वसन्तस्य धातोः विषये इदं कुत्र उगिदचाम् इत्यत्र अच्ग्रहणं ज्ञापकम् इति खलु अत्र न एवञ्च उगिदचां सर्वनामस्थाने अधातोः इति सूत्रमस्ति
तत्र उगीदचां सर्वनामस्थाने अधातोः अत्र अधातोः इति पदं मास्तु अंच उगीदचाम् अच् इत्यपि मास्तु तदा किं भवति सूत्रम् उगित् सर्वनामस्थाने इति सूत्रम् इदानीम् अंचु धातुः अंचु गतिपूजनयोः इति धातुः अंचु धातौ उकारस्य इत्संज्ञा वर्तते अतः अयम् उगित् उगित्वादेव अंचु धातोः अपि नुमागमः भवति एवञ्च सूत्रे अच् इति पदमपि नापेक्षितम् उगिदचां सर्वनामस्थाने अधातोः उगित् सर्वनामस्थाने इत्येतादेव सूत्रं क्रियते चेदपि अञ्चतेः उगित्वादेव नुमागमः सिद्ध्यति एवञ्च अच् ग्रहणं किमर्थम् इति चेत् अच् ग्रहणं नियमार्थम् कः नियमः धातोश्चेत् उगित् कार्यं तर्हि अञ्चतेरेव इति नियमः प्राप्यते पुनः अच् ग्रहणेन धातोः इति उगित् कार्यं भवति तर्हि अञ्च धातोः एव अन्येषां धातूनाम् उगित् अन्ये उगितः चेदपि उगित्वम् आश्रित्य कार्यं न भवति उदाहरणार्थं स्रंसु इति धातुरस्ति एवं ध्वंसु इति धातुः वर्तते अत्र उकारस्य इत्संज्ञा नास्ति किन्तु अनयोः नुमागमः न भवति स्रत् ध्वत् इत्यादीनि रूपाणि भवन्ति अधातोः इदानीम् इतोप्येकं पदमस्ति खलु उगिदचां सर्वनामस्थाने अधातोः अच् ग्रहणं नियमार्थम् इत्युक्तम् अधातोः इति पदं किमर्थम् इति चेत् अधातोः इति अधातुभूतपूर्वस्यापि नुमर्थम् अधातुः पूर्वं भूतः यः पूर्वं धातुः न आसीत् सः धातुः भवति चेदपि तस्यापि नुं भवति इत्येतदर्थम् अधातोः इति पदम् अधातुः पूर्वं भूतः अधातुपूर्वभूतपूर्वः अधातुभूतपूर्वस्यापि नुमागमार्थम् अधातुग्रहणम् अत्र प्रायः किञ्चित् व्याख्यानं पठामश्चेत् स्पष्टं भवेत् अत्र व्याख्याने विस्तरेण उक्तम् अत्र पश्यामः अधातोः इदानीं द्रष्टुं शक्येत अधातोः इतोपि पूर्वं कृते तु अज्ग्रहणे उक्तनियमलाभात् अत्र नुं न भवति इत्यर्थः कुत्र स्रत् ध्वत् इत्यादौ तर्हि एतावता एव सिद्धे अधातोः इति किमर्थम् इत्यतः आह अधातुपदं किमर्थम् इति चेत् तत्र आह अधातोः इति किम् आह अधातुः पूर्वं भूतः अधातुभूतपूर्वः पूर्वम् अधातुभूतस्यापि नुमर्थम् अधातोः इत्येतत् अधातोः इति पदं पूर्वं यः धातुः न तस्यापि नुमर्थम् ततश्च उगिदचां सर्वनामस्थाने इति एकं वाक्यम् तत्र अधातोः इत्यभावेपि अच् ग्रहणात् अधातोः उगितः इति लाभात् अधातोः उगितः नलोपिनः अञ्चतेश्च नुमागमः स्यात् इत्यर्थः सूत्रस्य यः अर्थः वर्तते कः अर्थः अस्ति सूत्रस्य अधातोः उगितः नलोपिनः अञ्चतेश्च नुमागमः भवति इति सूत्रार्थः सः सूत्रार्थः अधातोः इति पदाभावेऽपि सिद्ध्यति तत्र अच् ग्रहणमेव अच् ग्रहणं नियमार्थम् इत्युक्तम् एवञ्च उगिदचां सर्वनामस्थाने इति एकं वाक्यम् अधातोः इति अपरं वाक्यम् उक्तः नुमागमः अधातुभूतपूर्वस्यापि भवति इति द्वितीयस्य वाक्यस्य अर्थः अधातुभूतपूर्वस्यापि नुमागमः भवति प्रकृते च क्यजाचार विभुत्पत्त्यनन्तरं धातुत्वे सत्यपि
क्यजाद्युत्पत्तेः पूर्वम् अधातुत्वसत्त्वात् नुम् निर्बाधः इत्यर्थः। अतः पूर्वम् अयं धातुः न इत्यतः नुमागमः भवत्येव। एतत् सर्वम् उगिगचाम् इति सूत्रे भाष्ये स्पष्टम्। तत्र अयं विचारः चर्चितः अस्ति। अस्तु, एवञ्च किम् उक्तम् अत्र? उगिगचां सर्वनामस्थाने अधातोः इत्यत्र धातु एकं तु अच् ग्रहणं नियमार्थम् इत्युक्तं। धातोश्चेत् उगित्कार्यं तर्हि अञ्चतेरेव इति नियमः प्राप्यते, अन्यथा उगित्वादेव नुमागमः सिद्धः, एवञ्च अच् ग्रहणं नियमार्थम्। अधातोः इति पदम् अधातुभूतपूर्वस्यापि नुमर्थं। तस्मात् किं जातम्? अस्य प्रक्रिया नुमागमः अपि भवति, दीर्घः अपि भवति। अतः गोमान् गोमन्तौ गोमन्तः इति रूपम्। अत्र प्रायः अत्रापि अधातोः इति पदमस्ति, तत्रापि क्लेशः अस्ति। अत्वसन्तस्य अधातोः इति पदमस्ति। अधातोः इति पदम् असन्तस्य विषये एव। अतु असन्तस्य अंशद्वयमस्ति सूत्रे, अत्वन्तस्य विशेषणं न। अतः एव वृत्तौ कथं लिखितमस्ति? धातुभिन्न असन्तस्य इति लिखितम्। अत्वन्तस्य उपधायाः दीर्घः, धातुभिन्न असन्तस्य इति विवरणं कृतमस्ति। अधातोः इति असन्तस्य एव विशेषणम्, अत्वन्तस्य विशेषणं न। एवञ्च धातोः अपि अत्वन्तस्य दीर्घः भवत्येव, तदेव अत्र उक्तमस्ति। धातोः अपि अत्वन्तस्य दीर्घः। पुनश्च नुमागमः भवति उत न इति प्रश्ने नुमागमः अपि भवति। किमर्थं नुमागमः भवति? अयं पूर्वं धातुः नासीत्, गोमच्छब्दः। गोमच्छब्दात् सनादिप्रत्यये कृते एव धातुत्वम् आगतम्, अतः नुमागमः अपि भवति। एवञ्च कार्यद्वयमपि गोमत् इति धातोः प्रातिपदिके कृते कार्यद्वयमपि प्राप्यते। अस्तु, प्रश्नः अस्ति वा अत्र? अस्तु, एवञ्च धातोः इति स्थानद्वये अपि अस्ति। अत्वसन्तस्य धातोः, उगिदचां सर्वनामस्थाने अधातोः। तत्र भ्रमः भवति। अधातोः इति असन्तस्य विशेषणम् इति अत्र, तत्र अधातोः इति अधातु भूतपूर्वस्यापि नुमर्थम् इति तत्र अधातोः विषये। अग्रिमः शब्दः भवच्छब्दः। अत्र समापयामः इदं। भातेः डवतु इति प्रत्ययः उणादिसूत्रेण, अतः अयं डवतु प्रत्ययः उदित्, अतः उगिदचां सर्वनामस्थाने इत्यनेन नुमागमः भवति। अतु अन्तः अपि डवतु इति प्रत्ययः, अतः दीर्घोऽपि वर्तते। एवञ्च भवान् भवन्तौ भवन्तः, भवन्तं भवन्तौ, अग्रे नुमागमः नास्ति भवतः। शत्रन्तस्य तु अत्वन्तत्वाभावात् न दीर्घः। शत्रन्तः अपि शब्दः वर्तते, गच्छन् पठन् लिखन् एवं भवन् भवति इति भवन्। शत्रन्ते अत् इति अवशिष्यते, उगित् किन्तु अत्वन्तो न, शत्रु इति खलु प्रत्ययः। ऋकारस्य इत्संज्ञास्ति, अतः उगित्वं वर्तते। उगिदचां सर्वनामस्थाने इति नुमागमः भवितुमर्हति, दीर्घः न भवति। अतः भवन् भवन्तौ भवन्तः, भवन्तौ पठन् पठन्तौ पठन्तः इत्यत्र यथा तद्वत्। अस्तु, यत्र समापयामः। अग्रिमः ददच्छब्दः। अग्रिमे पाठे प्रायः समाप्यते हरन्त पुल्लिङ्गप्रकरणम्। अस्तु, तर्हि मङ्गलम्। फलित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।